वेलकम टू ईपीजी पी प्रोजेक्ट। पाठशाला प्रोजेक्ट अत्र ईपीजी पी जी सुस्वागतम सुस्वागत अहम् अहम वैद्यसुब्रमण्या अहम राष्ट्रीय संस्कृत संस्थान प्राध्यापक रूपेण व्याकरण कार्यरतः कार्यरत इदानीं शब्दरत्नव्याख्यासहिते प्रौढमनोरमा इत्याख्ये इख्ये ग्रंथे परीभाषा बोधयितुम् इच्छामि अत्र अत्रा इको अर्थः कः अर्थ विषयमधिकृत्य तथा गुणवृद्धिशब्दयोः अनुवृत्त्यावश्यकता अस्ति वा न वा इति विचारमधिकृत्य पदोपस्थितिपक्षः अत्र व्यवस्थापितः यः तं पक्षमधिकृत्य च अस्मिन् पाठे अहं पाठयितुम् ईहे ततः प्राक् पाठनीयस्य अंशस्य परिचयं ददामि संज्ञा च परिभाषा च विधिर्नियम एव च अतिदेशोऽधिकारश्च सूत्रम षड्विदं स्मृतम इत्यभ्युक्को अव्युक्तोऽपर्यत्या इदं सूत्रं परिभाषा सूत्रं भवति कानाम परिभाषा इति चेद् परिभाषा नाम अनियमे नियम कारिणी इति यत्र अनियमः प्रसज्यते तत्र नियमः क्रियते एतैः परिभाषा सूत्रैः गुणो भवति वृद्धिर्भवति इत्युक्ते इकः गुणो वा वृद्धिर्वा उत अणिकः गुणो वा वृद्धिर्वा इति संशये जाते इक एव गुणवृद्धि भवतः इति नियमः क्रियते अनेन सूत्रेण वृद्धिरादैच् इति सूत्रात् वृद्धिपदम् एवम् अदेङ्गुणः इति सूत्रात् गुणपदं च अनुवर्तते अनुवृत्ते ते पदे गुणवृद्धिशब्दपरे उच्चार्य इति शब्दः अद्याह्रियते अत्र तेन गुणवृद्धिशब्दोच्चारणपूर्वकगुणवृद्ध्योः विधानं तत्रैव इकः इति षष्ट्यन्तं उपतिष्ठते इत्यर्थः सम्पद्यते तेन त्यदादिनाम दिव औत् इत्यादौ इकः इति षष्ट्यन्तं पदं नोपतिष्ठते इति फलम् अत्र पाठे तच्छेषपक्षं दूषयित्वा इकः इति षष्ट्यन्तं उपतिष्ठते इति पदोपस्थितिपक्षः अत्र व्यवस्थाप्यते को नाम तच्छेषपक्षः इति अग्रे अस्मिन् पाठे स्पष्टीभविष्यति वृद्धिरादैच् इति सूत्रात् वृद्धिपदम् एवम् अदेङ्गुणः इति सूत्रात् गुणपदं च अनुवर्तते इति दीक्षितस्य आशयः परन्तु शब्दरत्नकारस्तु गुणवृद्धिपदयोः अनुवर्तमाने सति पुनः गुणवृद्धि शब्दो पादानम् गुणवृद्धि शब्दो चारण पूर्वक गुणवृद्धि विधाने लाक्षणिकम् इत्यभिप्रेति। एतत् सर्वं अत्र पाठे प्रतिपादितं भवति अस्मिन् पाठे चर्चानियां मुख्यां अंशाः भवन्ति इको गुणवृद्धि सूत्र इको गुणवृद्धि शब्द सूत्रार्थः तत्र एकाह इति षष्ठ्यंतं पदम् इति कथनम् तस्य अस्य सूत्रस्य प्रथमम् उदाहरणं ततः परं द्वितीयम् उदाहरणं ततः परं द्वितीयः अंशः भवति गुणवृद्धिपदानुवृत्त्यावश्यकता इति विषयम् अधिकृत्य गुणवृद्धिपदानुवृत्त्या लभ्यमानः अर्थः कः इत्यंशः अत्र चर्च्यते तदुत्तरं गुणवृद्धिशब्दोच्चारणपूर्वकगुणवृद्धिविधाने इकः इति षष्ट्यन्तपदोपस्थितिरूपार्थस्य फलम् तत्रैव सन्दर्भे गुणवृद्धिशब्दोच्चारणपूर्वकगुणवृद्धिविधाने इका इति षष्ट्यन्तपदोपस्थितिरूपार्थस्य फलस्य प्रथमम् उदाहरणं ततः पश्चात् तत्रैव द्वितीयम् उदाहरणम् एतान् विषयान् उक्त्वा ततः परं तृतीयः अंशः अत्र चर्च्यते गुणवृद्धिशब्दानुवृत्तौ शब्दरत्नकाराशयः तदुत्तरं चतुर्थः अंशः भवति

तच्छेष पक्ष नियम पक्ष योहो समत्वम तस्मिन्नेव भागे तच्छेष पक्ष नियम योहो विवरणम दत्वा तदुत्तरम तच्छेष पक्ष समत्वात् नियम पक्षे दोष व्यवस्थापनम एवं ततः पश्चात् सप्तमः अंशः भवति तच्छेष पक्षे दूषणोद्धारः तच्छेष पक्षे द्वौ दोषौ उक्तौ तत्र प्रथम दूषण आदौ तदुत्तरम तच्छेष पक्षे द्वितीय दूषण एवं तच्छेषपक्षे दोषे वारिते सति तस्य उपेक्षा किमर्थं कृता इत्यमुम् अंशमाधारीकृत्य अष्टमे अंशे च प्रतिपाद्यते अत्र इतऊर्ध्वं पाठं प्रति गच्छामः इकोगुणवृद्धिसूत्रस्य व्याख्याम् आदौ पश्यामः इकोगुणवृद्धिसूत्रार्थः इतः प्रस्तूयते इकोगुणवृद्धि इति हि सूत्रम् इकः गुणवृद्धि इति पदच्छेदः इकः इति इकस् इति षष्ट्यन्तस्य अनुकरणं भवति अर्थात् इक्शब्दात् षष्ट्येकवचनङस्प्रत्यये कृते इकस् इति रूपं तस्मात् इकस् इत्यस्मात् सुप्रत्यये सुलोपे रूपे विसर्गे च कृते इकः इति रूपं सिद्ध्यति एवं च इकः इक इत्येतस्य इकः इति षष्ट्यन्तं पदम् इत्यर्थः आयाति वृद्धिरादैच् इति सूत्रात् वृद्धिपदम् अदेङ्गुणः इति सूत्रात् गुणपदं च अत्र अनुवर्तते अनुवृत्ते ते पदे गुणवृद्धिशब्दपदे उच्चार्य इति शब्दः अत्र अध्याह्रियते अस्मिन् सूत्रे तथा च गुणः इति शब्दमुच्चार्य वृद्धिः इति शब्दमुच्चार्य यत्र गुणः वृद्धिश्च विधीयते तत्र इकः इति षष्ट्यन्तं पदम् उपतिष्ठते इति सूत्रार्थः सम्पद्यते

उदाहरणं पश्यामः भू इत्यस्मात् धातोः लट् लकारे विवक्षिते तिपि तिपम् निमित्ति कृत्वा कर्तृषपिति सूत्रेण शपि अनुबन्धलोपे च कृते भू आति इति जाते अंगस्य गुणः विधीयते अनेन सूत्रेण सार्वधातुका अर्धधातुका यो इति सूत्रेण सार्वधातुके प्रत्ये परे आर्दधातुके परे प्रत्यय परे अंगस्य अंग से गुण विधीय अत्र शत्यवय यहाँ अकार वर्त है सह साधाक सम्यक तिंशित साधाक सूत्रेण तस्य सार्वधातुक संज्ञा लभ्य तिंग प्रत्यना शित् प्रत्यना चार्वधाक चा। संज्ञा विधीये से तिंशित साधाक सूत्रेण शत्य शकार से लशक्वतद्धिते इति सूत्रेण इत्सम्यायाः सत्वात् अयं प्रपत्यः शीत जातः शीत्वात् अयम् सार्वधातुक सम्यकश्च अभवत् अतः तम् शीत प्रत्ययं निमित्ती कृत्य सार्वधातुक सम्यातस्य तम् सार्वधातुक प्रत्यय निमित्ती कृत्य अंगस्य गुणः प्रवर्तते इदानीं मनसि संशयः जायते सच गुणः सार्वधातुक अर्थधातुकयो इति सूत्रेण विधीयमानः

भो आती इति जाते ए च अयवायाव इति सूत्रेण ओकारस्य आवादेषे भवति इति रूपं संपन्नम् एवम च भू इत्यत्र भकारस्य स्थाने गुणः व्यावर्त्यते इति अस्य सूत्रस्य नियमत्वं सिद्ध्यति इता द्वितीयं उदाहरणं मृजेर वृद्धि इति अपरं सूत्रं वृद्धि विदायकं वर्तते वृद्धि शब्दमुच्चार्य मृजधातोः अङ्गसम्यकस्य वृद्धिः विधीयते अनेन सूत्रेण अतः वृद्धिशब्दमुच्चार्य मृज्धातोः वृद्धिविधानात् इकः इति षष्ट्यन्तं पदमुपतिष्ठते अस्मिन् सूत्रे एवं सति ऋकारस्य स्थाने वृद्धौ कृतायां रपरत्वे मार्ज् इति जाते जस्य षत्वे चर्त्वे मार्ज् इत्येवं रूपं सिध्यति एवं च मकारजकारयोः वृद्ध्यादेशवारणं සම්भाවති අනේන සූත්‍රයන ඉති අත්්‍රාප්‍යස්සේ නියමත්වුම් සූපපද්්‍යතයේ ඒවා. ඇයවංචා, නියම සූත්‍රසිේ එද ලක්ෂණම් නියමේ නියමකාරණී ඉති, පරිභාෂා සූත්‍රස්්‍යේ එද ලක්ෂණම් නියමේ නියමකාරණී ඉති තත්සාමාන්‍යම් පරිभाාෂ සූත්‍ර ක්ෂණමත්‍ර සමන් විතම් ृෘශ්‍යතයේ. ඉතaf පරම්, අස්මින් සූත්‍රයේ ගුණවෘද්ධිපදයෝහෝ අනුෘද්‍යාවශ්‍යතාම් අධිකෘ්‍යය ප්‍රතිපාදයාමී. ගුණවෘද්ධිපදානුවෘ්ධිහි ආවශ්‍යකි. तेन लभ्यमानः अर्थः कः इति च अत्र प्रतिपाद्यते वृद्धिरादैच् सूत्रात् वृद्धिपदम् अदेङ्गुणः इत्यस्मात् सूत्रात् गुणपदं च अनुवर्तते अनुवृत्ते ते गुणवृद्धिशब्दपरे उच्चार्य इति शब्दश्च अत्र अद्याह्रियते तथा च गुणः इति शब्दमुच्चार्य इति पदमुच्चार्य वृद्धिः इति शब्दमुच्चार्य गुणः यत्र विधीयते वृद्धिश्च यत्र विधीयते तत्र इकह इति षष्ट्यन्तं पदम् उपतिष्ठते इति अस्य सूत्रस्य अर्थः सिद्धो भवति अयमर्थश्च पूर्वसूत्राभ्यां गुणवृद्धिपदानुवृत्त्या एव अर्थात् गुणशब्दोच्चारणपूर्वक ह इत्ययम् अंशः पूर्वसूत्राभ्यां गुणवृत्तिपदा पदानुवृत्त्या एव सम्भवति एतादृश एव लब्धेन अर् अर्थ से किं फलम अग्रे स्पषीक्रिय है परंतु अस्थ से किंचिफल एवचव्वा पूर्वसूत्र गुणवृत्तिपो अति इत्यभिप्रायः तथा चुनबावर्तन लर्थक गुणवृद्धिशबोच्चारणपूर्वकगुणवृद्धिधे इकष्ट्यम पदम उपतिष्यद्या फलद्वयम् तत्र प्रथमं फलम् आदम् उक्त्वा द्वितीयं फलम् अग्रे प्रतिपादयामि गुणवृद्धि शब्दोच्चारण पूर्वक गुणवृद्धि विधाने इकः इति षष्ट्यन्तं पदम् उपतिष्ठते इत्यस्य अर्थस्य प्रथमं उदाहरणं इदानीं विविच्यते गुणः इति शब्दमुच्चार्य वृद्धिः इति शब्दमुच्चार्य च गुणः वृद्धिश्च यत्र विधीयते तत्र इका इति षष्ट्यन्तं पदम् उपतिष्ठते इति व्याख्यानस्य फलम् भवति इतो ऊर्ध्वं कत्यते यदि अस्मिन् सूत्रे गुणवृद्धि शब्दयोः अनुवृत्तिः न स्यात् तदा गुणः इति शब्दमुच्चार्य वृद्धिः इति शब्दमुच्चार्य गुणः वृद्धिश्चैत्र विधीयते तत्र इकः इति षष्ट्यन्तं पदम् उपतिष्ठते इत्ययमर्थः दुर्लभः स्यात् यद्ययमर्थः न सूत्रस्य तारीहि अनिष्ट प्रसंगः कुत्र गुण इति शब्दमुच्चार्य वृद्धि इति शब्दमुच्चार्य गुणः वृद्धिश्च एत्र विधीयते तत्र एकाह इति षष्ट्यंतं पदं उपदिष्टते इत्येतदर्थाभावे गुणशब्दोच्चारणं बिना वृद्धिशब्दोच्चारणं बिना यत्र गुणवृद्ध्योः विधानं तत्रापि एकाह इति षष्ट्यंतं पदं उपतिष्ठेत इत्यादिषु सूत्रेषु

වල ගුණ සම්යකස්ය අකාරසිය, ගුණශබ්දෝච්චාරණම් විනාවිධානාත, අත්්‍රාපි එක හයිති ශෂ්්‍යන්ත පදෝපස් හිතවූ අකාරාදේශ හා මකාර්ශයස්ථානයේ ඉෂ්ටහා, ඉකාරශ්‍ය ස්ථානේ ස්‍යාත එත්ත අාව අනිෂ්ටම්. තතාසති ඉමව් ඉතිරූපම් නස්යාාත, ප්‍රත්‍යත අනිෂ්ටමය වස්යාත. ්‍යදාදීනාම හිත්‍යत्र්‍ර එකහා ඉති පදස්ය අනුපස්තිත්‍යර්තම් ගුණ පදස්ය අනුවෘත්ත කාරයා ගුණ ශබ්ද මුචාරයයේ ත්‍ර ගුණ විදිහත ත්‍රඒ එක හිති ශෂ්්‍යයන්දම් පදම පතිෂ්ටය ති වක්ව්‍ය සතහසති ත්‍යදාදීනාම හා ඉත්‍යත්‍ර අකාරහ ගුණ සම්යකහ බිහිතස්චේදපී ගුණ ශබ්ද මුච්චාරයන විහිතහ ඉදිකාරණාත් තත්්‍ර ඒ හහිති ශෂ්ට්‍යයන්දම් පදම් නව උපතිෂ්ටතය. තතාසති ඉදම් ඔව ඉත්‍යවස්ථායම්

अनुबन्धलोपे रुत्वविसर्गयोः कृतयोः द्यौः इति रूपं सम्पद्यते दिव औत् इति सूत्रेण यद्यपि वृद्धिसम्यकः औकारः वर्णः विहितः तथापि वृद्धिशब्दमुच्चार्य न विहितः गुणः इति शब्दमुच्चार्य वृद्धिः इति शब्दमुच्चार्य गुणः वृद्धिश्च यत्र विधीयते तत्र इकः इति षष्ठ्यन्तं पदमुपतिष्ठते इत्येतदर्थाभावे अत्रापि सूत्रे केवलवृद्धिसम्यकस्य औकारस्य विधानात् इक इति षष्ट्यन्तपदोपस्थितौ औकारादेशः वकारस्य स्थाने इष्टः सः इकारस्य स्थाने स्यात् तथा सति द्यौः इति रूपं न स्यात् प्रत्युत अनिष्टमेव स्यात् अतः गुणवृद्धिशब्दयोः अनुवृत्तिः अवश्यं कर्तव्या येन गुण इति शब्दमुच्चार्य वृद्धिः इति शब्दमुच्चार्य गुणवृद्धिश्च यत्र विधीयते तत्र इकः इति षष्ट्यन्तं उपतिष्ठते इत्ययमर्थः च वक्तव्यः तेन दिव औत् त्यदादीनाम इत्यादौ गुणवृद्धिसम्यकयोः वर्णयोः विधानेऽपि गुणवृद्धिशब्दोच्चारणपूर्वकतया गुणवृद्ध्योः विधानाभावात् न एषु सूत्रेषु इकः इति षष्ट्यन्तं पदमुपतिष्ठते तथा च अनिष्टञ्च वार्यते अतः गुणवृद्धिपदयोः अनुवृत्तिकार्या तद्वारा अयमर्थश्च सम्पादनीय एव ततः परं गुणवृद्धिपदानुवृत्तौ शब्दरत्नकारस्य आशयं च अत्र प्रदर्शयामि अत्र शब्दरत्नकारस्तु गुणवृद्धिशब्दयोः अनुवृत्तिं विनैव अयमर्थः लभ्यते इति अभिप्रैति तत् कथमिति चेत् उच्यते गुणवृद्धिशब्दयोः अनुवर्तमाने सति पुनः गुणवृद्धिशब्दोपादानं सूत्रे गुणवृद्धि इति शब्दस्य लाक्षणिकत्वमेव सूचयति तच्च गुणवृद्धि इति पदं सूत्रे विद्यमानं गुणवृद्धिशब्दोच्चारणपूर्वकगुणवृद्धिविधानपरं लक्षणया वृत्त्या इत्यभिप्रैति शब्दरत्नकृत् अतः शब्दरत्नकारदिशा गुणवृद्धिशब्दयोः अनुवृत्तिः नापेक्षिता इति इत एव स्पष्टम् अवबुध्यते अथ चतुर्थः अंशः अत्र प्रतिपाद्यते गुणवृद्धि शब्दोच्चारणेपि इकहैति षष्ट्यंतं पदं आदगुणः वृद्धिरेचि इत्यत्र नो तस्य कारणं किं इति अत्र स्पष्टीक्रियते यद्यपि आदगुणः वृद्धिरेचि इत्यत्र गुणशब्दोच्चारणं कृत्वा गुणविधानेपि वृद्धिरेचि इत्यत्र वृद्धिशब्दोच्चारणं कृत्वा वृद्धिविधानेपि न तत्र इकहैति षष्ट्यंतस्य पदस्य उपस्थितिः किमर्थं इति चेत् तयोः सूत्रयोः एकः पूर्वपरयोः इत्यस्मिन् अधिकारे वर्तमानत्वात् पूर्वपरवर्णयोः स्थाने गुणसम्यकवृद्धिसम्यकादेशविधानात् स्थानिविषयकाङ्क्षायाः अर्थात् अत्र स्थानी कः इति प्रश्नस्य च अणुदयात् प्रयोजनाभावात् गुणवृद्धिशब्दोच्चारणेन गुणवृद्ध्योः विधानेपि न तत्र एकः इति षष्ट्यन्तस्य पदस्य उपस्थितिः त्यदादि नाम दिव औत् इत्यादौ तु स्थानिविषयकाङ्क्षायाः जायमानत्वात् अर्थात् तत्र स्थानीकः इति प्रश्नस्य नियमेन उदयात् तत्र इकः इति षष्ट्यन्तस्य पदस्य उपस्थितिः स्यादेव यदि गुणवृद्धिशब्दोच्चारणपूर्वकगुणवृद्धिविधानार्थकत्वं स्यात् अतः अपि च सार्वधातुकार्धातुकयोः मृजेर्वृद्धिः

इता ऊर्ध्वं पदोपस्थितिपक्षस्य व्यवस्थापनं इति विषयमधिकृत्य चर्चा अंकुरम पदोपस्थितिपक्षार्थस्य विवरणं अत्र दीयते इको गुणवृद्धि इति सूत्रेण इका इति षष्ठ्यंतं पदं उपतिष्ठते यत्र गुण इति शब्दमुच्चार्य वृद्धि इति शब्दमुच्चार्य गुणः वृद्धिश्च विधीयते इति पदोपस्थितिपक्षः व्यवस्थाप्यते अर्थात इका इति षष्ठ्यंतं

गुणवृद्धि शब्दोच्चारण पूर्वक गुणवृद्धि विधायके सूत्रे इकः इति षष्ट्यंतम पदम उपतिष्ठते इति अस्य सूत्रस्य अर्थवर्णनम पदो एव पदोपस्थिति पक्षः नाम एवं रीत्या इकः इति षष्ट्यंतम पदम यस्मिन् सूत्रे उपस्थितं भवति तस्मिन् सूत्रे संभवति सति सामानाधिकरण्येन विशेषणत्वेन अन्वयः यदि संभवति तदा वैयधिकरण्येन अन्वयश्च भवति

मिदधातोः अवयवस्य एकः गुणो भवति इति स मयदिकरणीयन अन्वयः सिध्यति अयमेव उपस्थितस्य एकाहि पदस्य सामानाधिकरण्येन अन्वयः वयदिकरणीयन अन्वयः इति च इता ऊर्ध्वं षष्ठमं अंशं अधिकृत्य अत्र चर्चां कुर्महा तच्छेश पक्ष नियमपक्षयोः समत्वं प्रतिपाद्य तच्छेषपक्षस्य दूषणं प्रदीयते तद्वारा नियमपक्षेऽपि दोषस्य सत्वं प्रतीयते इत ऊर्ध्वम् अयञ्च पदोपस्थितिपक्षः तच्छेषपक्षं दूषयित्वा व्यवस्थापितः तर्हि अस्माकं मनसि पुनः प्रश्नः कश्चन समुदेति को नाम अयं तच्छेषपक्षः इति तदत्र प्रतिपाद्यते गुणः इति शब्दमुच्चार्य वृद्धिः इति शब्दमुच्चार्य गुणः वृद्धिश्च यत्र विधीयते तत्र स च गुणसम्यकः वर्णः वृद्धिसम्यकः वर्णः च इकस्थाने एव न तु अनिकः इत्यर्थवर्णनं कस्मात् कारणात् उपेक्षते इति चेत् तादृशव्याख्यानस्य तच्छेषपक्षे एव परिसमाप्तिः इति तच्छेषपक्षश्च भाष्ये दूषितः अतः तच्छेषपक्षमधिकृत्य अत्र वक्तव्यम् वक्तव्यमापद्यते तद्धि तस्य शेषः तच्छेषः इति तत्पुरुषसमासो वा तत् शेषः यस्य इति बहूरिः समासो वा अत्र बोध्यः शेषः इति शब्दस्य अङ्गम् अथवा विशेषणम् इत्यर्थः गुणवृद्धिशब्दोच्चारणपूर्वकगुणवृद्धिविधायके सूत्रे अङ्गाधिकारात् उपस्थितस्य अलोन्त्यस्य इत् सूत्रस्य तथैव गुणवृद्धिशब्दोच्चारणपूर्वकगुणवृद्धिविधानात् उपस्थितस्य इकः इति षष्ट्यन्तस्य पदस्य च කාමචාරයන විශේෂණ විශේෂ්‍ය භාවයන අන්වයාභවති. අම්තිශ්‍ය එකහා ඉතිවා, ඉගන්තස්යාංග්‍ය ඉතිවා ඉගන්තස්්‍යයාංග්‍යය අන්ති්‍යස්්‍ය ඉතිවා. සාර්වධාතුක ආර්ධාතකය ඔහු ඉතිසූත්‍රයේ, අංගස්්‍ය හිති සූත්‍රස්ය අධිකාරශ්‍ය සත්වාත්, තස්්‍යච ස්ථාන ශෂ්්‍යන්තත්වත් අලෝන්තියස් ඉති පරිවාශා සූත්‍රම් උපතිෂ්ඨතය ඒමම් ගුණහිති ශබ් මුච්චරය ගුණ විධානත්. तत्र सूत्रे इकः षष्ठ्यन्तस्य पदस्य च उपस्थितौ उभयोः परस्परं कामचारेण विशेष्यविशेषणभावेन अन्वयः क्रियते तथा च अन्त्यस्य इकः गुण गुणो भवति अथवा इगन्तस्य अन्त्यस्य गुणो भवति इत्यर्थः लभ्यते अयमेव तच्छेषपक्षो नाम तच्छेषपक्षसमत्वात् नियमपक्षे दोषव्यवस्थापनम् इतः ऊर्ध्वं प्रस्तूयते तच्छेषपक्षः दुष्टः तत्क्षेत्र पक्ष समत तो पक्ष वर्तते अतः नियमा पक्षे पी दोषा हस्ती हा इत्यर्था हायाती तत्कथम तत्प्रतिपाद्यते इदानी यद्यप्यायामर्था साधु हु इति भाती तथा अपि मिदेर गुणा इत्यादौ दोषफ प्रसज्यते अर्थात तत्क्षेत्र पक्षे न यो अर्था लब्धा सा अर्था साधुरेव इति भाती तथा मिदेर्गुणः एवं मृजेर्वृद्धिः इत्यत्र च उपस्थितयोः अन्त्यस्य इकः इति पदयोः परस्परं विशेष्यविशेषणभावेन अन्वयः न सम्भवति परस्परं विरोधात् यतः अन्ते इग्वर्णस्य अभावात् अङ्गस्य इगन्तत्वाभावाच्च तथा च मिदेर्गुणः इत्यादौ स्थाणिनः अनिर्णयात् गुणः वृद्धिश्च सर्वादेशत्वेन प्रवर्तेत अतः तच्छेश पक्षः भाष्ये दूषितः एवं तच्छेश पक्षः भाष्ये दूषितः इति कारणात् नियमपक्षेपि भी अस्ति विशे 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 इति कथं वक्तुं शक्यते इति चेद् उच्चते तस्मिन् पक्षे यादृश विशेष्य विशेषण भावः असम्भवः तयोः तादृश एवं विशेषण विशेष्य भावः असम्भवः प्राचीनोक्त नियमपक्षेपि इति कारणात् तत्रापि नियम पक्षे पूर्वोक्त दोष से समुद्भवात् नियम यम तच्छेष पक्ष समत्वात् त्याज्यः भवति अतः तच्छेष पक्षत्वात् नियम त्यज्यते एतावता तच्छेष पक्ष नियम पक्षयोः समत्वं प्रतिपाद्य उभयत्रापि दोष व्यवस्थापनं कृतम् इतः परं शब्दकौस्तुभे बट्टोजिदीक्षितेन तच्छेशपक्षस्य दूषणं वारितं वर्तते तत्र द्वाभ्यां उपायाभ्यां तच्छेशपक्षे दूषणवारणं कृतं वर्तते तत्र क्रमशः एकैकं उपायं पश्यामः तच्छेशपक्षे दूषणोद्धारः शब्दकौस्तुभे प्रोक्तः बट्टोज् दीक्षितेन सच दूषणोपायश्च इत्तम मिदेर गुणहायति सूत्रस्थस्य मिदेहे शब्दस्य तादृशं व्याख्यानमुच्यते एणम् अयम् दोषः परिहरितो भवति तछेषपक्षाश्रय मिदेर्गुण मृजेवृद्धि दोषा मिधेगुण सूत्रस्थ से मिधे शब्द से तादृशं व्याख्या क्रिय है ये अयम दोषा पिहृ मिधे इत मिद मि अर्था मिधापय इकार संपन्न मिद इि तिधे अर्थ मिद धापय इकार से तथा

अतः मिदेर्गु दोष से अभाेसपक्षाश्रये तस्त्रे दोषा तछेसक्षे द्वितीयदूषण वरण कथम पशा तछेसक्षाश्रये मृजेवृद्धि द्वितय दोष उद्भावित आसपी दोष अ मृजेवृद्धि सूत्रोत्तर अचोन्यनीति सूत्र वर्त है

वृद्धिः अचस्थाने स्थाने भवति इत्यर्थसिद्ध्या अत्रापि सूत्रे स्थानिनः सुस्पष्टतया निर्णयात् न अलोन्त्यस्य इति परिभाषासूत्रस्य उपस्थितिः नापि वृद्धिशब्दमुच्चार्य वृद्धिविधानेन ना तत्र इकः इति षष्ट्यन्तस्य पदस्य उपस्थितिः इति उभयोः न वा परस्परं विशेषणविशेष्यभावेन अन्वयस्य सम्भवः इति मृजेर्वृद्धिः इत्यत्रापि दोषः परिहृतो वर्तते अतः इको गुणवृद्धि इत्यस्मिन् सूत्रे तच्छेषपक्षाश्रयेणे न कश्चन दोषः अस्ति इति अत्र दीक्षितेन शब्दकौस्तुभे प्रतिपादितः वर्तते तथापि अस्मिन् तच्छेषपक्षे दोषणोद्धारे कृतेपि तस्य उपेक्षा कृता दृश्यते किमर्थं तस्य कारणं किम् एवं सति पक्षोऽयं किमर्थं दूषितः यद्यस्य दोषासत्त्वे अभी च पदोपस्थित पक्ष एवं किमर्थम व्यवस्था भाष्यकारेण चेदुच्य किंगीति चीज सूत्र किंगिन्निमित्ते इग्लक्षणे गुणवृद्धि न स्तः इति तस्य सूत्रस्य अर्थः इग्लक्षणे गुणवृद्धि न स्तः इत्यस्य इकः इति शब्दमुच्चार्य ये गुणवृद्धि न प्राप्नुतः ते न इत्यर्थः एवं सति नियमपक्षाश्रयने अथवा तच्छेषपक्षाश्रयने वा इकः इति पदं नोपस्थितं भवति तथा च भिन्नम् इत्यादौ लघूपधगुणे प्राप्ते किङिति च इति सूत्रेण गुणवृद्धिनिषेधो न स्यात् यतः इकः इति षष्ट्यन्तस्य पदस्य तत्र अनुपस्थित्या निषेधा निषेधाप्रवृत्तिः कारणं तेन गुणे कृते अनिष्टं स्यात् भिन्नमिति रूपं न स्यात् अतः भिन्नमित्यादौ किङिति च इत्यत्र गुणनिषेधो यथा स्यात् तदरतम पदोपस्थिति पक्षः आश्रयनीय एव तथाच मिदेर गुणः इत्यादि तच्छेष पक्षाश्रयने दोषाभावेपि भिन्न इत्यादि लघुपदगुणे कर्तव्ये दोषस्य सत्वात् तच्छेष पक्षः त्याज्य एव तत्समकक्षत्वात् प्राचीनोक्त नियमपक्षोपि परित्यज्यते एवराधांतः तथाच इकः इति षष्ठ्यन्तं पदम् इति ಭಾಷ್ಯಕಾರೋಕ್ತ ಏವ ಸರ್ವಾತ್ಮನ ಸ್ವೀಕರ್ತವ್ಯ ತಾಯನ್ ಪಕ್ಷ ಅಥವಾ ಪದೋಪಸ್ಥಿತಿಪಕ್ಷ ಸಾಮೀಚನ ಅತ್ರ ಇಶ್